ॐ अथ शुक्रकवचम्। ॐ अस्य श्रीशुक्रकवचमहामन्त्रस्य भरद्वाज ऋषिः अनुष्टुप् छन्दः शुक्रो देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकम् मम शुक्रग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः भां अंगुष्ठाभ्यां नमः भीं तर्जनीभ्यां नमः भूं मध्यमाभ्यां नमः भैं अनामिकाभ्यां नमः भौं कनिष्ठिकाभ्यां नमः भः करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः भां हृदयाय नमः भीं शिरसे स्वाहा भूं शिखायै वषट् भैं कवचाय हुं भौं नेत्रत्रयाय वौषट् भः अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् शुक्रं चतुर्भुजं देवं साक्षमालाकमण्डलुं दण्डहस्तं च वरदं द्युतिज्वालाङ्गशोभितं शुक्लाम्बरधरं पूज्यं शुक्लमालानुलेपनं वज्राभरणसंयुक्तं किरीटमकुटोज्ज्वलं श्वेतवाहरथारूढं मेरुं यान्तं प्रदक्षिणम् मृणालकुन्देन्दुपयोहिमप्रभं सिताम्बरं स्निग्धवलक्ष्यमालिनं समस्तशास्त्रश्रुतितत्त्वदर्शनं ध्यायेत् कविं वाञ्छितवस्तुसिद्धये। अथ कवचम् शिरो मे भार्गवः पातु फालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे श्रीचन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः रसनामुशनाः पातु कर्णं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु वक्षो योगविदाम्बरः अक्षमालाधरो रक्षेत् कुक्षिं मे च कृपाकरः कटिं मे पातु विश्वात्मा सक्थिनी सर्वपूजितः जानुनी तु भृगुः पातु जङ्घे मे महताम्बरः गुल्भौ गुणनिधिः पातु पादौ मे पाण्डराम्बरः सर्वाण्यङ्गानि मे पातु शुक्रः कविरहर्निशम् फलश्रुतिः य इदं कवचं दिव्यं पठेत् श्रद्धा समन्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः।